नमो नमः आयच्छद्भ्यश्च भो नमः नमः सृजितेभ्यो वेदभ्यश्च भो नमो नमः सुपदेभ्यो जाग्रद्भ्यश्च भो नमः ॐ शयानेभ्यः आसीनेभ्यश्च भो नमो ॐ नमः तिष्ठेभ्यो धावभ्यश्च भो नमः नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो स्वेभ्यो सपतिभ्यश्च भो नमो नमः आप्यादीभ्यो यन्तिभ्यश्च भो नमो नमः ओङ्कारायत्रिविक्रम हतिश्च भो नमः नमः गणेभ्यो गणपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमः घृतभ्यो घृतपतिभ्यश्च भो नमो नमो विरूपेभ्यो विष्णुरूपेभ्यश्च भो नमः नमः सेनाभ्यः सेनानीभ्यश्च भो नमो नमो